श्रीमन्नारायणीयं दशकं 93 चतुर्विंशति गुरवः। बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्वक्त्वा चरेयं सकलमपि जगत् वीक्ष्य मायाविलासम् नानात्वात् भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विधिर्वा व्यासेदो वा कथं तौ त्वयि निहितमते वीतवैषम्यबुद्धेः क्षुत्तृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरः तज्जनिर्दुर्लभैव तत्राप्यात्मात्मनः स्यात् सुहृदपि च रिपुः यस्त्वयीन्यस्तचेताः तापोच्चित्तेरुपायं स्मरति स हि सुहृत् स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते कैव न हि गुरुः लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिः न हि चलति ततः सक्षमां शिक्षयेयं गृह्णीयामीश तत्तत् विषयपरिचये व्यप्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशात् भातु निर्लेपता च स्वच्छस्य पावनोऽहं मधुर उदकवत् वह्निवन्मास्म गृह्णां सर्वान् नीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयां पुष्टिर्नष्टिः कलानां शशिन इव तनोः नात्मनोऽस्तीति विद्यां तोया दिव्यस्तमार्ताण्डवदपि च तनो श्वेकतां त्वत्प्रसादात् स्नेहात् व्यादातपुत्र प्रणयमृतकपोतायितो मास्म भुवं प्राप्तं प्राश्नन् सहेय शुदमपि शयुवत् सिन्धुवत्स्याम् अगाधः मापप्तं योषिदादौ शिखिनिशलभवत् भृङ्गवत्सारभागी भूयासं किन्तु तद्वत् धनचयनवशात् माहमीश प्रणेशम् मा बध्यासं तरुण्या गज इव वशया नार्जयेयं धनौघं हर्तान्यस्तं हि माध्वी हर इव मृगवत् मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये जश इव बलिशे पिङ्गलावन्निराशः सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिशोऽन्यैर्न हन्यै वर्तेयत्यक्तमानः सुखमतिशिशुवत् निस्सहायश्चरेयं कन्याया एकशेषो वलय इव विभो वर्जितान् योऽन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृदिव स्मावृदायानघोषं गेहे श्वन्यप्रणीतेषु अहिरिव निवसान् युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं शपयसि जगदित्यूर्णनाभात् प्रतीयां त्वच्चिन्ता त्वत्स्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विड्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं
त्यज पवनपुराधीश यत्प्रेमहेतोः गेहे वित्ते कलत्रा दिशु च विवशिताः त्वत्पदं विस्मरन्ति सोऽयं वह्नेषु नो वा परमिह परतः साम्प्रतं चाक्षिकर्ण त्वग्जिह्वाद्या विकर्षन् त्यवशमत इतः कोऽपि न त्वत्पदाब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नाना भवान्ते समधिगतममुं मुक्तिदं विप्रदेहं क्षुद्रेहाहन्त मामा क्षिपविषयरसे पाहि मां मारुतेश नारायण अखिलगुरो भगवान् नमस्ते।